वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरदा सरदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात्। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ఓం గం గణపతయే నమః సద్గురవే నమః శ్రీ మహాసరస్వత్యై నమః శ్రీలక్ష్మీ నారాయణాభ్యాం నమః ఓం శ్రీ పరమాత్మనే నమః గురువాయుపురాధీశం విష్ణుం నారాయణం హరిం వాసుదేవం జగన్నాథం కృష్ణం వందే జగద్గురుం నారాయణ భట్టతిరికృతం శ్రీమన్నారాయణీయం సప్తాహ పారాయణ క్రమేణ షష్ఠ దివస పారాయణం ప్రారంభం. షష్ఠమ దివస పరంగా 76 నుంచి 90వ దశకం వరకు చెప్పుకోవాలమ్మా. 76వ దశకం ఉద్ధవుని దౌత్యం. గత్వా సాందీపనిమథ చతుషష్టి మాత్రైరహోభిః సర్వజ్ఞస్త్వం సహ ముసలినా सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनादाहृतं दक्षिणार्धं दत्त्वा तस्मै निजपुरमगा नादयन् पाञ्चजन्यम्. श्रीलक्ष्मीनारायणाभ्यां नमः. स्मृत्वा स्मृत्वा पशुपशुदृशः प्रेम भार प्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोरुद्धवं तं किं चामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन्. श्रीलक्ष्मीनारायणाभ्यां नमः. त्वन्माहात्म्य प्रथिमपि सुनं गोकुलं प्राप्य सायं त्वद्वार्ताभिर्बहुसरमयामासनन्दं यशोदां प्रातर्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्या समीयुः. श्रीलक्ष्मीनारायणाभ्यां नमः. दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषाभिरामं स्मृत्वा स्मृत्वा तव विलसितान्योच्चकैस्तानितानि क्रुद्धालापाः कथमपि पुनर्गद्गदां वाचमूचुः
सौजन्यादीन्निजपरभिधामाप्यलं विस्मरन्त्यः। श्रीलक्ष्मीनारायणाभ्यां नमः। श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन, क्वासौ कान्तो नगरसुदृशां हा हरे नाथ पायाः। आश्लेषाणाममृतवपुषो हन्त ते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तकावा। श्रीलक्ष्मीनारायणाभ्यां नमः। रासक्रीडालुलितललितं विस्लथत्केशपाशं मन्दोद्भिन्नाश्रमजलकणं लोभनीयं त्वदङ्गं। कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शयेति, प्रेमोन्मादाद्भुवनमदना त्वत्प्रियास्त्वां विलेपुः। श्रीलक्ष्मीनारायणाभ्यां नमः। एवं प्रायैर्विवशवचनैराकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् सोऽथ विज्ञानगर्भैः। भूयस्ताभिर्मुदितमतिभिस्त्वन्मयीभिर्वधूभिः त्वत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि। श्रीलक्ष्मीनारायणाभ्यां नमः। त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मिथस्सैव चोत्स्वापलापाः। चेष्टाः प्रायस्त्वदनुकृतयस्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयम्। श्रीलक्ष्मीनारायणाभ्यां नमः। राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति, त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव। इत्याद्येव प्रवदति सखी त्वत्प्रियो निर्जने मां। इत्थं वादैररमयदयं त्वत्प्रियामुत्पलाक्षीम्। श्रीलक्ष्मीनारायणाभ्यां नमः। येष्यामिद्रागनुपगमनं केवलं कार्यभारात्, विश्लेषेऽपि स्मरणदृढता सम्भवान् मास्तु खेदः। ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः, तुल्यो वः स्यादिति तव गिरासो सोकरान्निर्व्यथास्ताः। श्रीलक्ष्मीनारायणाभ्यां नमः। एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वा, किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु। इत्यानन्दाकुलमुपगतं गोकुलादुद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि मामयोघात्। ఉద్ధవుని దౌత్యమ్మను 76వ దశకం సమాప్తం. 77వ దశకం జరాసంధాదులతో యుద్ధం.
ముచుకుందుని అనుగ్రహించుట. సైరం ధ్యాస్తదనుచిరం స్మరాతురాయాః యాతో భూసులలితముద్ధవేన సార్ధం ఆవాసం త్వదుపగమోత్సవం సదైవ ధ్యాయంత్యాః प्रतिदिनवाससज्जिकायाः. श्रीलक्ष्मीनारायणाभ्यां नमः। उपगते त्वयि पूर्णमनोरथां प्रमदसम्भ्रमकं प्रपयोधरां विविधमाननमादधतीं मुदा रहसितां रमयां च कृषे सुखम्। श्रीलक्ष्मीनारायणाभ्यां नमः। पृष्ठावरं पुनरसाववृणोद्वराकी भूयस्त्वया सुरतमेव निशान्तरेषु सायुज्यमस्त्विति वदेद्बुधयेव कामं सामीप्यमस्त्वनिशमीत्यपि नाब्रवीत् किम्। श्रीलक्ष्मीनारायणाभ्यां नमः। ततो भवान् देवनिशासु कासुचिन् मृगीदृशं तां निभृतं विनोदयन् अदादुपश्लोक इति श्रुतं सुतं स नारदात् सात्वततन्त्रविद् बभौ। श्रीलक्ष्मीनारायणाभ्यां नमः। अक्रूरमन्दिरमितोऽथ बलोद्धवाभ्याम् अभ्यर्चितो बहुनुतो मुदितेन तेन येनं विसृज्य विपिनागतपाण्डवेय वृत्तं निवेदिथ तथा धृतराष्ट्रचेष्टाम् विघाताज्ञामातुः परमसुहृदो भोजनृपतेः जरासन्धेरुन्धत्यनवधिरुषां धेयथ मधुरां तथाद्यैर्द्योर्लब्धैः कतिपयबलस्त्वं बलयुतः त्रयोविंशत्यक्षौहिणी तदुपनीतं समहृताः। श्रीलक्ष्मीनारायणाभ्यां नमः। बद्धं बलादथ बलेव बलोत्तरं त्वं भूयो बलोद्यमरसेन मुमोचितैनं निःशेषदिग्जय समाहृत विश्वसैन्यात् कोऽन्यस्ततो हि बलपौरुषवांस्तदानीम्। श्रीलक्ष्मीनारायणाभ्यां नमः। भग्नसलग्नहृदयोऽपि नृपैः प्रणुन्नो युद्धं त्वया व्यथितषोडश कृत्वा एवम् अक्षौहिणी शिव शिवास्य जघन्थ विष्णो सम्भूय सैकनवतित्रिशतं तदानीम्। श्रीलक्ष्मीनारायणाभ्यां नमः। अष्टादशेस्य समरे समुपेयुषि त्वं दृष्ट्वा पुरोथ यवनं यवनत्रिकोट्या त्वष्ट्राविधाप्य पुरमासु पयोधि मध्ये तत्राथ योगबलतः स्वजनानवैषीः। श्रीलक्ष्मीनारायणाभ्यां नमः। पद्भ्यां त्वं पद्ममालीचकित इव पुरा निर्गतो धावमानो म्लेच्छे सेनानुयातो वधसुकृतविहीनेन शैले न्यलैषीः। सूक्तेनाङ्घ्र्याहतेन
द्रुतमथ मुचुकुन्देन भस्मीकृतेऽस्मिन् भूपायास्मै गुहान्ते सुललितवपुषा तस्थिषे भक्तिभाजे। श्रीलक्ष्मीनारायणाभ्यां नमः। ऐक्ष्वाकोऽहं विरक्तोऽस्म्यखिलनृपसुखे त्वत्प्रसादैककाङ्क्षी। हा देवेति स्तुवन्तं वरविततिषु तं निःस्पृहं वीक्ष्य हृष्यन् मुक्ते स्तुल्यां च भक्तिं धुतसकलमलां मोक्षमाप्यासु दत्त्वा कार्यं हिंसा विशुद्ध्यै तप इति च तदा प्रार्थलोकप्रतीत्यै। श्रीलक्ष्मीनारायणाभ्यां नमः। तदनु मथुरां गत्वा हत्वा च मुं यवनाहृतां मगधपतिना मार्गे सैन्यैः पुरेव निवारितः चरमविजयं दत्त्वायास्मै प्रदाय पलायितो जलधिनगरीं यातो वातालयेश्वर पाहि माम्। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. జరాసంధాదులతో యుద్ధం ముచుకుందుని అనుగ్రహించుటాను 77వ దశకం సమాప్తం. 78వ దశకం శ్రీకృష్ణునకు రుక్మిణి సందేశం. త్రిదశవర్ధకి వర్ధిత కౌసలం త్రిదశ దత్త సమస్త విభూతిమత్ జలధిమధ్యగతం త్వమభూషయో నవపురం వపురంచితరోచిషా. శ్రీలక్ష్మీనారాయణాభ్యాం నమః. దదుషిరేవత భూభృతిరేవతీం హలభృతే తనయాం విధిశాసనాత్ महितमुत्सवघोषमपूपुषः समुदितैर्मुदितैः सह यादवैः. श्रीलक्ष्मीनारायणाभ्यां नमः. अथ विदर्भसुतां खलु रुक्मिणीं प्रणयिनीं त्वयि देव सहोदरः त्वयमदीत्पत चेदि महीभुजे स्वतमसा तमसाधुमुपाश्रयन्. श्रीलक्ष्मीनारायणाभ्यां नमः. चिरधृतप्रणया त्वयि बालिका सपदि काङ्क्षितभङ्गसमाकुला तव निवेदयितुं द्विजमादिशेत् स्वकदनं कदनङ्गविनिर्मितम्. श्रीलक्ष्मीनारायणाभ्यां नमः. द्विजसुतोऽपि च तूर्णमुपाययौ तव पुरं हि दुरासदं मुदमवाप च सादरपूरितः स भवतापहृता स्वयं. श्रीलक्ष्मीनारायणाभ्यां नमः. स च भवन्तमवोचत कुण्डिने नृपसुता खलु राजति रुक्मिणी त्वयि समुत्सुकया निजधीरता रहितया हितया प्रहितोऽस्म्यहम्. श्रीलक्ष्मीनारायणाभ्यां नमः. तव हृतास्मि पुरैव गुणैरहं हरति मां किल चेदि नृपोऽधुना अयि कृपालय पालय मामिति प्रजगदे जगदेकपते त्वया. श्रीलक्ष्मीनारायणाभ्यां नमः. असरणां यदि मां त्वमुपेक्षसे सपदि जीवितमेव जहाम्यहम् इति गिरासुतनोरतनोद्भृशं
सुहृदयं हृदयं तव कातरम्। श्रीलक्ष्मीनारायणाभ्यां नमः। अकथयस्त्वमथैनमये सखे तदधिका मम मन्मथवेदना। नृपसमोक्षमुपेत्य हराम्यहं तदयितां दयितामपि ते क्षेणाम्। श्रीलक्ष्मीनारायणाभ्यां नमः। प्रेमुदितेन च तेन समं तदा रथगतो लघुकुण्डिनमेयिवान् गुरुमरुत्पुरनायका मे भवान् वितनुतां तनुतामखिलापदाम्। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. శ్రీకృష్ణునికి రుక్మిణి సందేశం అను 78వ దశకం సమాప్తం. 79వ దశకం రుక్మిణి స్వయంవరం. బలసమేత బలానుగతో భవాన్ పురమగాహత భీష్మకమానితః ద్విజసుతం త్వదుపాగమవాదినం ధృతరసా తరసా ప్రణనామ సా. శ్రీలక్ష్మీనారాయణాభ్యాం నమః. भुवनकान्तमवेक्ष्य भवद्वपुर्नृपसुतस्य निशम्य च चेष्टितं विपुलखेदजुषां पुरवासिनां सरुदितैरुदितैरगमन्निशा. श्रीलक्ष्मीनारायणाभ्यां नमः. तदनुवन्दितुमिन्दुमुखी शिवां विहितमङ्गलभूषणभासुरा निरगमद्भवदर्पितजीविता स्वपुरतः पुरतः सुभटावृता. श्रीलक्ष्मीनारायणाभ्यां नमः. कुलवधूभिरुपेत्य कुमारिका गिरिसुतां परिपूज्य च सादरं मुहुरयाचत तत्पदपङ्कजे निपतिता पतितां तव केवलम्. श्रीलक्ष्मीनारायणाभ्यां नमः. समवलोक्य कुतूहलसङ्कुले नृपकुले निभृतं त्वयि च स्थिते नृपसुता निरगाद्गिरिजालयात् सुरुचिरं रुचिरञ्जितदिङ्मुखा. श्रीलक्ष्मीनारायणाभ्यां नमः. भुवनमोहनरूपरुचा तदा विवसिताखिलराजकदम्बया त्वमपि देव कटाक्षविमोक्षणैः प्रमदया मदयाञ्च कृषे मनाक्. श्रीलक्ष्मीनारायणाभ्यां नमः. क्वनुगमिष्यसि चन्द्रमुखीति तां सरसमेत्य करेण हरन् क्षणात् समधिरोप्य रथं त्वमपाहृथा भुवि ततो विततो निनदो द्विषाम्. श्रीलक्ष्मीनारायणाभ्यां नमः. क्वनु गतः पशुपालयिति क्रुधा कृतरणाय दुभिश्च जिता नृपा न तु भवानुदचाल्यत तैरहो सुनकैरिव केसरी. श्रीलक्ष्मीनारायणाभ्यां नमः. तदनुरुक्मिणमागतमाहवे वधमुपेक्ष निबध्य विरूपयन् हृतमदं परिमुच्य बलोक्तिभिः पुरमया रमया सह कान्तया. श्रीलक्ष्मीनारायणाभ्यां नमः. नवसमागमलज्जितमानसां प्रणयकौतुकजृम्भितमन्मथाम् अरमय खलु नाथ यथा सुखं
प्रहसितां हसितां सुलसन्मुखीं। श्रीलक्ष्मीनारायणाभ्यां नमः। विविधनर्मभिरेव महर्निशं प्रमदमाकलयन् पुनरेकदा ऋजुमतेः किल वक्रगिरा भवान् वरतनोरतनोदति लोलताम्। श्रीलक्ष्मीनारायणाभ्यां नमः। तदधिकैरथलालनकौशलैः प्रणयिनीमधिकं सुखयन्निमाम्। अयि मुकुन्द भवच्चरितानि नः प्रगदतां गदतान्तिमपाकुरु। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. రుక్మిణీ స్వయంవరం అను 79వ దశకం సమాప్తం. 80వ దశకం స్యమంతకోపాఖ్యానం. సత్రాజితస్త్వమథ లుబ్ధవదర్కలబ్ధం దివ్యం స్యమంతకమణిం భగవన్నయాచీః తత్కారణం బహువిధం మమ భాతి నూనం తస్యాత్మజాం త్వయి రతాం చలతో వివోఢుం. श्रीलक्ष्मीनारायणाभ्यां नमः. अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा वृषेणस्तद्भ्राता गलभुवि वहन् प्रापमृगायाम् अहन्नेनं सिंहो मणिमहसि मांसभ्रमवशात् कपीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान्. श्रीलक्ष्मीनारायणाभ्यां नमः. शेषं सुहसत्राजिद्गिरमनुजनास्त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमपि गतो भूः कपिगुहाम्. श्रीलक्ष्मीनारायणाभ्यां नमः. भवन्तमवितर्कयन्नतिवयाः स्वयं जाम्बवान् मुकुन्दशरणं हि मां कैहरोद्युमीत्यालपन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं तव समर्चनं व्यधितभक्तचूडामणिः. श्रीलक्ष्मीनारायणाभ्यां नमः. बुद्ध्वाथ तेन दत्तां नवरमणीं वरमणिं च परिगृह्णन् अनुगृह्णन्नमुमागाः सपदि च सत्राजिते मणिं प्रादाः. श्रीलक्ष्मीनारायणाभ्यां नमः. तदनु स खलु व्रीडालोलो विलोलविलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यैवादान्मणिं गहनाशयः. श्रीलक्ष्मीनारायणाभ्यां नमः. व्रीडाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाह कथयाथ कुरून् प्रयाते हि गान्धिनेय कृतवर्मगिरा निपात्य सत्राजितं शतधनुर्मणिमाजहार. श्रीलक्ष्मीनारायणाभ्यां नमः.
शोकात् कुरूनुपगतामवलोक्य कान्तां हत्वा द्रुतं शतधनुं समहर्षयस्तां रत्ने सशङ्क इव मैथिलगेहमेत्या रामो गदां समशिशिक्षत धार्तराष्ट्रम्। श्रीलक्ष्मीनारायणाभ्यां नमः। अक्रूर एष भगवन् भवदीच्छयैव सत्राजितः कुचरितस्य युयोज हिंसाम् अक्रूरतो मणिमना हृतवान् पुनस्त्वं तस्यैव भूतिमुपधातुमिति ब्रुवन्ति। श्रीलक्ष्मीनारायणाभ्यां नमः। भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयः तस्यैव का पथमतिः कथमीश जाता विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव। श्रीलक्ष्मीनारायणाभ्यां नमः। यातं भयेन कृतवरुमयुतं पुनस्तं आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामाकुचान्तरशयः पवने सपायाः। श्रीलक्ष्मीनारायणाभ्यां नमः। स्यमन्तकोपाख्यानं मनु 80వ దశకం సమాప్తం. శ్రీమన్నారాయణీయం 81వ దశకం. శ్రీకృష్ణుడు కాళింది మొదలగు కన్యలను వివాహమాడుట. స్నిగ్ధాం ముగ్ధాం సతతమపి తాం లాలయన్ సత్యభామాం యాతో భూయ సహ ఖలు తయా యాజ్ఞసేనీ వివాహం పార్థ ప్రీత్యై పునరపి మనాగాస్థితో హస్తిపుర్యాం శక్రప్రస్థం పురమపి విభో संविधायागतो भूः। श्रीलक्ष्मीनारायणाभ्यां नमः। भद्रां भद्रां भवधवरजां कौरवेणार्ध्यमानां त्वद्वाचातामाहृतकुहनामस्करीशक्रसूनुः तत्र क्रुद्धं बलमनुनयन् प्रेत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सत्यभामा सहायः। श्रीलक्ष्मीनारायणाभ्यां नमः। तत्र क्रीडन्नपि च यमुनाकूलदृष्टां गृहीत्वा तां काळीं दीं नगरमगमः खाण्डवप्रीणिताग्निः भ्रातृत्रस्तां प्रणयविवशां देवपैतृष्वसेयीं राज्ञां मध्ये सपदि जहृषे मित्रविन्दामवन्तीम्। श्रीलक्ष्मीनारायणाभ्यां नमः। सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां तां बद्ध्वा सपापि च वृषभरान् सप्तमूर्तिर्निमेषात् भद्रां नामा प्रददुरथ ते देवसन्तर्दनाद्याः तत्सोदर्यां वरदा भवतः सापि पैतृष्वसेयी। श्रीलक्ष्मीनारायणाभ्यां नमः।
पार्थार्ध्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यम् लक्षं छित्त्वा सफरमवृथा लक्ष्मणां मद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोथ त्वां सुरपतिगिरा भौमदुश्चेष्टितानि। श्रीलक्ष्मी नारायणाभ्यां नमः। स्मृतायातं पक्षिप्रवरमधिरूढस्त्वमगमो वहन्नङ्के भामामुपवनमिव रातिनगरम् विभिन्दन् दुर्गाणि त्रुटितपृतनाशोणितरसैः पुरं तावत् प्राग्ज्योतिषमकुरुथा शोणितपुरम्। श्रीलक्ष्मी नारायणाभ्यां नमः। मुरस्त्वां पञ्चास्यो जलधिवनमध्यादुदपतत् सचक्रे चक्रेण प्रदलितशिरामं क्षुभवता चतुर्दं तैर्दं तावलपतिभिरिंधानसमरम् रथाङ्गेन छित्त्वा नरकमकरोस्तीर्ण नरकम्। श्रीलक्ष्मी नारायणाभ्यां नमः। स्तुतो भूम्या राज्यं सपदि भगदत्तेस्य तनये गजं चैकं दत्त्वा प्रजिघयिथ नागान् निजपुरीं खलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणामपि च धनराशिं च विपुलम्। श्रीलक्ष्मी नारायणाभ्यां नमः। भौमापाहृतकुण्डलं तददितेर्दातुं प्रयातो दिवम् शक्राद्यैर्महितः समं दयितयाद्युस्त्रीषु दत्तप्रिया हृत्वा कल्पतरुं वृषाभिपतितं जिह्वेन्द्रमभ्यागमः तत्तु श्रीमददोषयीदृश इति व्याख्यातुमेव कृताः। श्रीलक्ष्मी नारायणाभ्यां नमः। कल्पद्रुं सत्यभामा भुवि सृजन् द्व्यष्टसहस्रयोषाः स्वीकृत्य प्रेत्यगारं विहितबहुवपुर्लालयन् केलिभेदैः आश्चर्यान्नारदालोकितविविधगतिस्तत्र तत्रापि गेहे भूये सुरुवासु कुर्वन् दश दश तनयान् पाहि वातालयेश। శ్రీలక్ష్మీ నారాయణాభ్యాం నమః. శ్రీకృష్ణుడు కాళింది మొదలగు కన్యలను వివాహమాడుట నరకాసురుని వధించుటను 81వ దశకం సమాప్తం. 82వ దశకం ఉషా పరిణయం. నృగమహారాజునకు శాప విముక్తి. प्रेद्युम्नो रौक्मिणेयः खलु तव कलाशम्भरेणाहृतस्तं हत्वा सहोक्तो निजपुरमहरद् रुक्मिकन्यां च धन्यां तत्पुत्रो अथानिरुद्धो गुणनिधिरव हद्रोचनां रुक्मिपौत्रीं तत्रोद्वाहे गतस्त्वं न्यवधिमुसलिना
रुक्म्यपि द्यूतवैरात्। श्रीलक्ष्मीनारायणाभ्यां नमः। बाणस्य बलिसुतस्य सहस्रबाहोः माहेश्वरस्य महिता दुहिता किलोषा त्वत्पौत्रमेनमनिरुद्धमदृष्टपूर्वम् स्वप्नेऽनुभूय भगवन् विरहातुराभूत्। श्रीलक्ष्मीनारायणाभ्यां नमः। योगिन्यतीव कुशला खलु चित्रलेखा तस्या सखी विलिखति तरुणानशेषान् तत्र निरुद्धमुषया विदितं निशायाम् आनेष्टयोगबलतो भवतो निकेतात्। श्रीलक्ष्मीनारायणाभ्यां नमः। कन्यापुरे दयितया सुखमारमन्तम् चैनं कथं च न बबन्धुषि सर्वबन्धौ श्रीनारदोक्ततदुदन्तदुरन्तरोषैः त्वं तस्य शोणितपुरं यदुभिर्न्यरुन्धाः। श्रीलक्ष्मीनारायणाभ्यां नमः। पुरीपालशैलप्रियदुहितृनाथोऽस्य भगवान् समं भूतव्रातैर्यदुबलमशङ्कं निरुरुधे महाप्राणो बाणो झटिति युयुधानेन युयुधे गुहं प्रेद्युम्नेन त्वमपि पुरहन्त्रा जघटिषे। श्रीलक्ष्मीनारायणाभ्यां नमः। निरुद्धाशेषास्त्रे मुमुहुषितवास्त्रेण गिरिशे धृता भीताः प्रमथकुलवीराः प्रमथिताः परास्कन्दत्स्कन्दः कुसुमशरबाणैश्च सचिवः सकुम्भाण्डो भाण्डं नवमिव बलेन सुबिभिदे। श्रीलक्ष्मीनारायणाभ्यां नमः। चापानां पञ्चशेत्या प्रसभमुपगते छिन्नचापेऽथ बाणे व्यर्धे याते समेतो ज्वरपतिरशनैर्ज्वरीत्वज्वरेण ज्ञानी स्तुत्वाथ दत्वा तव चरितजुषां विज्वरं सज्वरोगात् प्रायो अन्तर्जानवन्तोऽपि च बहुतमसा रौद्रचेष्टा हि रौद्राः। श्रीलक्ष्मीनारायणाभ्यां नमः। बाणं नानायुधोग्रं पुनरभिपतितं दर्पदोषाद्वितन्वन् निर्लूनाशेषदोषं सपदि बुबुधुषा शङ्करेणोपगीतः तद्वाचाशिष्टबाहुद्वितयमुभयतो निर्भयं तत्प्रियं तं मुक्त्वा तद्दत्तमानो निजपुरमगमः सा निरुद्धः सहोषः। श्रीलक्ष्मीनारायणाभ्यां नमः। मुहुस्तावच्चक्रं वरुणमजयो नन्दहरणे यमं बालानीतौ दवदहनपाने निलसखं विधिं वत्सस्ते ये
गिरिशमिह बाणस्य समरे विभो विश्वोत्कर्षी तदयमवतारो जयति ते। श्रीलक्ष्मी नारायणाभ्यां नमः। द्विजरुषाकृकलासवपूर्धरं नृगनृपं त्रिदिवालयमापयन् निजजने द्विजभक्तिमनुत्तमाम् उपदिशन् पवनेश्वर पाहि माम्। श्रीलक्ष्मी नारायणाभ्यां नमः। ఉషాపరిణయం నృగమహారాజునకు శాప విముక్తి అను 82వ దశకం సమాప్తం. 83వ దశకం పౌండ్రక వధ, బలరాముని ప్రతాపం. రామే అథ గోకులగతే ప్రమదా ప్రసక్తే हूतानुपेतयमुनादमने मदान्धे स्वैरं समारमतिसेवकवादमूढो दूतं न्ययुङ्क्त तव पौण्ड्रकवासुदेवः। श्रीलक्ष्मी नारायणाभ्यां नमः। नारायणोऽहमवतीर्ण इहोऽस्मि भूमौ धत्से किल त्वमपि मामकलक्षणानि उत्सृज्यतानि शरणं व्रजमामिति त्वां दूतो जगादसकलैर्हसितः सभायाम्। श्रीलक्ष्मी नारायणाभ्यां नमः। दूतथयातवति यादव सैनिकैस्त्वं यातो ददर्शिथव पुः किल पौण्ड्रकीयं तापेन वक्षसि कृताङ्कमनल्पमूल्या श्रीकौस्तुभं मकरकुण्डलपीतचेलम्। श्रीलक्ष्मी नारायणाभ्यां नमः। कालायसं निजसुदर्शनमस्यतोऽस्या कालानलोत्करकिरेण सुदर्शनेन शीर्षं चकर्तिथ ममूर्दिथ चास्य सेनां तन्मित्रकाशिपशिरोऽपि चकर्धकास्याम्। श्रीलक्ष्मी नारायणाभ्यां नमः। जाड्येन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूढमतिश्चिरं सः सायुज्यमेव भवदैक्यधिया गतोऽभूत् को नाम कस्य सुकृतं कथमित्यवेयात्। श्रीलक्ष्मी नारायणाभ्यां नमः। काशीश्वरस्य तनयोऽथ सुदक्षिणाख्यः सर्वं प्रपूज्य भवते विहिताभिचारः कृत्यानलङ्कमपि बाणरणातिभीतैः भूतैः कथञ्चन वृतैः सममभ्यमुञ्चेत्। श्रीलक्ष्मी नारायणाभ्यां नमः। तालप्रमाणचरणामखिलं दहन्तीं कृत्यां विलोक्य चकितैः कथितोऽपि पौरैः द्यूतोत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्थमासु विससर्जितकालचक्रम्। श्रीलक्ष्मी नारायणाभ्यां नमः। अभ्यापतत्यमितधाम्नि भवन्महास्त्रे हा हेति विद्रुतवती खलु घोरकृत्या
रोषात् सुदक्षिणमदक्षिणचेष्टितं तं पुप्लोषचक्रमपि काशीपुरीमधाक्षीत्। श्रीलक्ष्मीनारायणाभ्यां नमः। स खलु द्विविधो रक्षोघाते कृतोपकृतिः पुरा तव तु कलयामृत्यं प्राप्तुं तदा खलतां गतः नरकसचिवो देशक्लेशं सृजन्नगरान्तिके झटिति हलिनायुध्यन्नद्धा पपाततलाहतः। श्रीलक्ष्मीनारायणाभ्यां नमः। साम्बं कौरव्यपुत्रीहरणनियमितं सान्त्वनार्धीकुरूणां यातस्तद्वाक्यरोषोद्धृतकरिनगरो मोचयामास रामः। ते घात्याः पाण्डवेयैरिति यदुपृतनां नामुचेस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्त्यै निषेवे। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. పౌండ్రకవధ బలరాముని ప్రతాపమ్మను 83వ దశకం సమాప్తం. 84వ దశకం సమంత పంచకయాత్ర. క్వచిదథ తపనోపరాగకాలే పురి నిదధత్కృతవర్మకామసూను యదుకులమహిళావృతసుతీర్థం సముపగతోసి సమంతపంచకాఖ్యం. శ్రీలక్ష్మీనారాయణాభ్యాం నమః. బహుతరజనతాహితాయ తత్ర త్వమపి పునన్ వినిమజ్య తీర్థతోయం ద్విజగణపరిముక్తవిత్తరాసిః సమమిలథాః కురు పాండవాదిమిత్రైః. శ్రీలక్ష్మీనారాయణాభ్యాం నమః. तव खलु दयिता जनैः समेता द्रुपदसुता त्वयि गाढभक्तिभारा तदुदितभवदाहृति प्रकारैरतिमुमुदे सममन्य भामिनीभिः. श्रीलक्ष्मीनारायणाभ्यां नमः. तदनु च भगवन् निरीक्ष्य गोपानतिकुतुकादुपगम्यमानयित्वा चिरतरविरहातुराङ्गरेखाः वसुपवधूसरसं त्वमन्वयासीः. श्रीलक्ष्मीनारायणाभ्यां नमः. सपदि च भवदीक्षणोत्सवेन प्रमुषितमानहृदां नितम्बिनीनाम् अतिरसपरिमुक्तकञ्चुलीके परिचयहृद्यतरे कुचेन्यलैषीः. श्रीलक्ष्मीनारायणाभ्यां नमः. रिपुजनकलहैः पुनः पुनरुमे समुपगतैर्यति विलम्बनाभूत् इति कृतपरिरम्भणे त्वयिदाग्रतिविवशा खलु राधिका निलील्ये. श्रीलक्ष्मीनारायणाभ्यां नमः. अपगतविरहव्यथास्तदातारहसि विधाय ददाथ तत्त्वबोधं परमसुखचिदात्मकोऽहमात्मेत्युदयतु
वह स्फुटमेव चेतसीति। श्रीलक्ष्मीनारायणाभ्यां नमः। सुखरसपरिमिश्रितो वियोगः किमपि पुरा भवदुद्धवोपदेशैः समभवदमुतः परं तु तासां परमसुखैक्यमयी भवद्विचिन्ता। श्रीलक्ष्मीनारायणाभ्यां नमः। मुनिवरनिवहैस्तवाथ पित्रा दुरितसमायशुभानि पृच्छमानैः त्वयि सति किमिदं शुभान्तरैरित्युरहसितैरपि याजितस्तदासौ। श्रीलक्ष्मीनारायणाभ्यां नमः। सुमहतीयजने वितायमाने प्रमुदितमित्रजने सहैव गोपाः यदुजनमहितास्त्रिमासमात्रं भवदनुषङ्गरसं पुरेव भेजुः। श्रीलक्ष्मीनारायणाभ्यां नमः। व्यपगमसमये समेत्य राधां दृढमुपगूह्य निरीक्ष्य वीतखेदां प्रमुदितहृदयः पुरं प्रयातः पवनपुरेश्वर पाहि मां गदेभ्यः। श्रीलक्ष्मीनारायणाभ्यां नमः। సమంత పంచకయాత్రాను 84వ దశకం సమాప్తం. 85వ దశకం యుధిష్ఠిరుని రాజసూయ యాగం, శిశుపాల వధ. తతో మగధ భూభృతాచిర నిరోధ సంక్లేశితం శతాష్టకయుతాయుత ద్వితయమీశ భూమిభృతాం अनाथ शरणायते कमपि पूरुषं प्राहिणोत् अयाचत समागधक्षपणमेव किं भूयसा। श्रीलक्ष्मीनारायणाभ्यां नमः। यियासुरभिमागधं तदनु नारदोदीरितात् युधिष्ठिरमखोद्यमादुभयकार्यपर्याकुलः विरुद्धजैनोध्वरादुभयसिद्धिरुत्युद्धवे शेषं सुषिनिजैः समं पुरमियेथ युधिष्ठिरीम्। श्रीलक्ष्मीनारायणाभ्यां नमः। अशेषदयितायुते त्वयि समागते धर्मजो विजित्य सहजैर्महीं भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन्नः भक्तदासायितम् भवन्तमहिमागधे प्रहितवान् स भीमार्जुनम्। श्रीलक्ष्मीनारायणाभ्यां नमः। गिरिव्रजपुरं गतास्तदनु देवयूयं त्रयो यया च समरोत्सवं द्विजमिषेण तं मागधम् अपूर्णसुकृतं त्वं पवनजेन संग्रामयन् निरीक्ष्य सहजिष्णुना त्वमपि राजयुध्वा स्थितः। श्रीलक्ष्मीनारायणाभ्यां नमः। अशान्तसमरोद्धतं विटपपाटनासंज्ञया निपात्य जरससुतं पवनजेन निष्पाटितं विमुच्य नृपतिन्मुदा समनुगृह्य भक्तिं परां दिदेशिथगतस्पृहानपि च
धर्मगुप्त्यै भुवः। श्रीलक्ष्मीनारायणाभ्यां नमः। प्रचकृषि युधिष्ठिरे तदनुराजसूयाध्वरम् प्रसन्नभृतकीभवत् सकलराजकव्याकुलम् त्वमप्ययि जगत्पते द्विजपदावने जादिकम् चकर्ध किमु कथ्यते नृपवरस्य भाग्योन्नतिः। श्रीलक्ष्मीनारायणाभ्यां नमः। ततः सवनकर्मणि पूजाविधिं विचार्य सह देववागनुगतः स धर्मात्मजः व्यधत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषम् भुवनमेव तृप्तिं दधौ। श्रीलक्ष्मीनारायणाभ्यां नमः। ततः सपदि चेदिपो मुनीन् रूपेषु तिष्ठत्स्वहो सभाजयति को जडः पशुपदुर्दुरूढं वटुम् इति त्वयि सदुर्वचो विततिमुद्वमन्नासनात् उदापतदुदायुधः समपतन्नमुं पाण्डवाः। श्रीलक्ष्मीनारायणाभ्यां नमः। निवार्य निजपक्षगानभिमुखस्य विद्वेषिणः त्वमेव जहृषे शिरोदनुजदारिणा स्वारिणा जनुस्त्रितयलब्धया सततचिन्तया शुद्धधीः त्वया सपरमेकतामधृत योगिनां दुर्लभम्। श्रीलक्ष्मीनारायणाभ्यां नमः। ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् खलः स तु सुयोधनोद्धतमनः सपत्नश्रिया मयार्पितसभामुखे स्थलजलभ्रमादभ्रमीत्। श्रीलक्ष्मीनारायणाभ्यां नमः। तदा हसितमुत्थितं द्रुपदनन्दनाभीमयोः अपाङ्गकलयो विभो किमपि तावदुजृम्भयन् धराभरनिराकृतौ सपदि नाम बीजं वपन् जनार्दनमरुत्पुरीनिलय पाहि मामयात्। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. యుధిష్ఠిరుని రాజసూయ యాగం అను 85వ దశకం సమాప్తం. శ్రీమన్నారాయణీయం 86వ దశకం. సాల్వాదుల వధ, భారత యుద్ధం. साल्वो भैष्मी विवाहे यदुबलविजितश्चन्द्रचूडाद्विमानम् विन्दन् सौभं समायित्वयि वसति कूरूंस्त्वत्पुरीमभ्यभांक्षीत् प्रेद्युम्नस्तं निरुन्धन् निखिलयदुभटैर्न्यग्रहीदुग्रवीर्यं तस्यामात्यं द्युमन्तं यजनि च समरसप्तविंशत्यहान्तम्. श्रीलक्ष्मीनारायणाभ्यां नमः.
तावत्त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यम् सौभेशं तं न्यरुन्धाः स च किल गदया सर्गमभ्रंशयते मायातातं यहिंसीदपि तव पुरतस्तत्त्वयापीक्षणार्थम् नाज्ञायीत्याहुरेके तदिदमवमतं व्यासयेव न्यषेधीत्। श्रीलक्ष्मी नारायणाभ्यां नमः। क्षिप्त्वा सौभं गदाचूर्णितमुदकनिधौ मंशुसाल्वेऽपि चेक्रेणोत्कृते दन्तवक्त्रः प्रसभमभिपतन्नभ्यमुञ्चेद्गदान्ते कौमोदक्या हतोऽसावपि सुकृतनिधिः चैद्यवत्प्रपदैक्यं सर्वेषामेष पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतारः। श्रीलक्ष्मी नारायणाभ्यां नमः। त्वय्यादूते अथ जाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दं त्यायाग्नसेन्याः सकरुणमकृताश्चेलमालामनन्ताम् अन्नान्तप्राप्तशर्वांसजमुनिचकित द्रौपदी चिन्तितोऽथ प्राप्तस्याकान्नमस्नन् मुनिगणमकृतास्तृप्तिमन्तं वनां ते। श्रीलक्ष्मी नारायणाभ्यां नमः। युद्धोद्योगे अथ मन्त्रे मिलति सति वृतः फल्गुणेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दौत्यकृत्पाण्डवार्धम् भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्याहृण्वन् विस्वरूपं मुनिसदसि पुरीं क्षोभयित्वा गतो भूः। श्रीलक्ष्मी नारायणाभ्यां नमः। जिष्णोस्त्वं कृष्णसूतः खलु समरमुखे बन्धुघाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्ययेकोऽयमात्मा को वध्यः कोऽत्र हन्ता तदिह वधभियं प्रोजयिमय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयथा दर्शयन् विश्वरूपम्। श्रीलक्ष्मी नारायणाभ्यां नमः। भक्तोत्तम से अथ भीष्मे तव धरणिभरक्षेपकृत्यैकसक्ते नित्यं नित्यं विभिन्दत्यवनिभृदयुतं प्राप्तपादे प्राप्तसादे च पार्धे निःशस्त्रत्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली वाधावन् प्राञ्जलिं तं नतशिरसमथो वीक्ष्य मोदादपात
वीक्ष्य मोदादपागाः। श्रीलक्ष्मीनारायणाभ्यां नमः। युद्धे द्रोणस्य हस्तिस्थिररणभगदत्तेरितं वैष्णवास्त्रं वक्षस्याधत्तचक्रस्थगितरविमहाः प्रार्थयेत् सिन्धुराजम् नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृतमौलिं तत्रेतत्रापि च पार्थं किमिव न हि भवान् पाण्डवानामकार्षीत्। श्रीलक्ष्मीनारायणाभ्यां नमः। युद्धादौ तीर्थगामी स खलु हलधरो नैमिषे क्षेत्रमृच्छन् अप्रत्युत्थायि सूतक्षयकृदथ सुतं तत्पदे कल्पयित्वा यज्ञघ्नं वल्वलं पर्वणि परिदलयन् स्नाततीर्थोरणान्ते सम्प्राप्तो भीमधुर्योधनरणमशमं वीक्ष्य यातः पुरीं ते। श्रीलक्ष्मीनारायणाभ्यां नमः। संसूक्तद्रौपदेयक्षपणहतधियं द्रौणिमेत्य त्वदुक्त्या तन्मुक्तं ब्रह्ममास्त्रं समहृतविजयो मौलिरत्नं च जह्रे उच्चित्यै पाण्डवानां पुनरपि च विशत्युत्तरागर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल जठरमगाश्चक्रपाणिर्विभो त्वम्। श्रीलक्ष्मीनारायणाभ्यां नमः। धर्मौघं धर्मसूनोरभिदधदखिलं छन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कलब्रह्मभूयम् संयाज्याथा स्वमेधैस्त्रिभिरतिमहितैर्धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात्। శ్రీలక్ష్మీనారాయణాభ్యాం నమః. సాల్వాదుల వధ భారత యుద్ధ వృత్తాంతం అను 86వ దశకం సమాప్తం. 87వ దశకం కుచేలోపాఖ్యానం. కుచేలనామా భవతః సతీర్థ్యతాం గతః స సాందీపనిమందిరే ద్విజః त्वदेकरागेण धनादिनिःस्पृहो दीनानि निन्ये प्रशमी गृहाश्रमी। श्रीलक्ष्मीनारायणाभ्यां नमः। समानशीलापि तदीयवल्लभा तथैव नोचित्तजयं समेयुषी कदाचिदूचे बत वृत्तिलब्धये रमापतिः किं न सखा निषेव्यते। श्रीलक्ष्मीनारायणाभ्यां नमः। इतीरितोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मुदावहे तदा त्वदालोकनकौतुकाद्ययौ वहन् पटान्ते
पृथुकानुपायनम्। श्रीलक्ष्मीनारायणाभ्यां नमः। गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैव्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवातिसंभावनया तु किं पुनः। श्रीलक्ष्मीनारायणाभ्यां नमः। प्रपूजितं तं प्रिययाजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्धनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने। श्रीलक्ष्मीनारायणाभ्यां नमः। त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदासिते त्वया कृतं कृतं नन्वियतेति सम्भ्रमाद्रमाकिलोपेत्य करं रुरोधते। श्रीलक्ष्मीनारायणाभ्यां नमः। भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेकनिशां महासुखं बतापरेद्युर्द्रविणं विनाययौ विचित्ररूपस्तव खल्वनुग्रहः। श्रीलक्ष्मीनारायणाभ्यां नमः। यदि ययाचिष्यमदास्यदच्युतो वदामि भारां किमतिव्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधीः पुनः क्रमादपश्यन् मणिदीप्रमालयन्। श्रीलक्ष्मीनारायणाभ्यां नमः। किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्टः स ददर्श वल्लभां सखीपरीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुताम्। श्रीलक्ष्मीनारायणाभ्यां नमः। सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोऽमृतं ययौ त्वमेव मापूरितभक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गदान्। श्रीलक्ष्मीनारायणाभ्यां नमः। కుచేలోపాఖ్యానం మను 87వ దశకం సమాప్తం. 88వ దశకం అర్జున గర్వభంగం. प्रागेवाचार्यपुत्राहृतिनिशमनया स्वीयषट्सूनुवीक्षां काङ्क्षं त्या मातुरुक्त्या सुतलभुवि बलिं प्राप्यते नार्चितस्त्वं धातुस्यापाधिरण्यान्वितकसिपु भवान् सौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयथाः पूर्वपुत्रान् मरीचेः। श्रीलक्ष्मीनारायणाभ्यां नमः। श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलास्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुग्रहीतु कामो मिथिलां प्रापिथ तापसैः समेतः। श्रीलक्ष्मीनारायणाभ्यां नमः। गच्छन् विमूर्तिरुभयोर्युगपन्निकेतं
एकेन भूरि विभवैर्विहितोपचारः अन्येन तद्दिनभृतैश्च फलोदनाद्यैः तुल्यं प्रसेदिथ ददाथ च मुक्तिमाभ्याम्। श्रीलक्ष्मीनारायणाभ्यां नमः। भूयोऽथ द्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्ध्यादिति किल कथयन् विश्ववोढाप्यसोढाः जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमतमपदप्रेक्षणेनेति मन्ये। श्रीलक्ष्मीनारायणाभ्यां नमः। नष्टास्तास्य पुत्राः पुनरपि तव तूपेक्षया कष्टवादः स्पष्टो जातो जनानामथ तदवसरे द्वारकामापपार्धः मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्य प्ररोदम् श्रुत्वा चक्रे प्रतिज्ञामनुपहृतसुतः सन्निवेक्ष्ये कृशानुम्। श्रीलक्ष्मीनारायणाभ्यां नमः। माने सत्त्वामपृष्ट्या द्विजनिलयगतो बाणजालैर्महास्त्रैः रुन्धानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे यां यामैन्द्रीं तथान्यासुरवरनगरीर्विद्यया साद्य सद्यो मोघोद्योगः पतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत्। श्रीलक्ष्मीनारायणाभ्यां नमः। सार्धं तेन प्रतीचीं दिशमतिजविनास्यन्दनेनाभियातो लोकालोकं व्यतीतस्तिमिरभयमथो चक्रधाम्ना निरुन्धम् चक्रधाम्ना निरुन्धन् चक्रां सुक्लिष्टदृष्टिं स्थितमथ विजयं पश्य पश्येति वारां पारे त्वं प्रददर्शः किमपि हि तमसां दूरदूरं पदं ते। श्रीलक्ष्मीनारायणाभ्यां नमः। तत्रासीनं भुजङ्गाधिपशयनतले दिव्यभूषायुधाद्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गम् मूर्तीनामीशितारं परमिहतिसृणामेकमर्धं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमिथक्षेमरूपम्। श्रीलक्ष्मीनारायणाभ्यां नमः। युवां मावेवद्वावधिकविवृतां तर्हि ततया विभिन्नौ संद्रष्टुं स्वयमहमहर्षं द्विजसुतान् नयेतं द्रागेतानिति खलु वितीर्णान् पुनरमून्
द्विजायादायादाः प्रणुत महिमा पाण्डुजनुषा। श्रीलक्ष्मी नारायणाभ्यां नमः। एवं नानाविहारैः जगदभिरमयन् वृष्णिवं सम्प्रपूष्णन् यीजानो यज्ञभेदैरतुलविहृतिभिः प्रीणयन्नेन नेत्राः भूभारक्षेपदं भात् पदकमलजुषां मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षाद्यदुषुमनुजतारूषितस्त्वं व्यलासीः। श्रीलक्ष्मी नारायणाभ्यां नमः। प्रायेण द्वारवत्यामवृतदयितदा नारदस्त्वद्रसार्द्रः तस्माल्लेभे कदाचित् खलु सुकृतनिधिस्त्वत्पिता तत्त्वबोधम् भक्तानामग्रयायी स च खलु मतिमानुद्धवस्त्वत्तयेव प्राप्तो विज्ञानसारं स किल जनहितायाधुनास्ते बदरियाम्। श्रीलक्ष्मी नारायणाभ्यां नमः। सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुरागप्रभृतिभिरतुलैः आश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताममृतपदमगुः सर्वतः सर्वलोकाः सत्वं विश्वार्तिशान्त्यै पवनपुरपते भक्तिपूर्यै च भूयाः। श्रीलक्ष्मी नारायणाभ्यां नमः। అర్జున గర్వభంగం మను 88వ దశకం సమాప్తం. 89వ దశకం వృకాసురవధ భృగు పరీక్షణం. रमा जाने जाने यदिह तव भक्तेषु विभवो न सम्पद्य सद्यस्तदिह मद कृत्वा दशमिनां प्रशान्तिं कृत्वैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रम् न खलु भवदीयेच्युतिकथा। श्रीलक्ष्मी नारायणाभ्यां नमः। सद्यः प्रसादरुषितान् विधिशङ्करादीन् केचिद्विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति बत कष्टमदीर्घदृष्ट्या सृष्टं वृकासुर उदाहरणं किलास्मिन्। श्रीलक्ष्मी नारायणाभ्यां नमः। शकुनिजः स तु नारदमेकदा त्वरिततोषमपृच्छदधीश्वरम् स च दिदेश गिरीशमुपासितुं न तु भवन्तमबन्धुमसाधुषु। श्रीलक्ष्मी नारायणाभ्यां नमः। तपस्तप्त्वा घोरं स खलु कुपितः सप्तमदिने शिरश्छित्त्वा सद्यः पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रं
शिरसि करदानेन निधनं जगन्नाथद्वौरे भवति विमुखानां क्व सुबधीः। श्रीलक्ष्मी नारायणाभ्यां नमः। मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत्सोऽथ रुद्रं दैत्याद्भीत्यास्मदेशो दिशि वलते पृष्ठतो दत्तदृष्टिः तूष्णीके सर्वलोके तव पदमधिरोक्ष्यन्तमुद्वीक्ष्य सर्वं दूरादेवाग्रतस्त्वं वटुवटुवपुषा तस्थिषे दानवाय। श्रीलक्ष्मी नारायणाभ्यां नमः। भद्रं ते शाकुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करोष्यङ्गुलीमङ्गमौळौ इत्थं त्वद्वाक्यमौ मूढशिरसि कृतकरसोपतच्छिन्नपातं भ्रंशो ह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव। श्रीलक्ष्मी नारायणाभ्यां नमः। भृगुं किल सरस्वती निकटवासिनस्तापसाः त्रिमूर्तिषु समादिशन्नधिकसत्त्वतां वेदितुम् अयं पुनरनादरादुदितरुद्धरोषे विधौ हरेऽपि च जिहिंसिषौ गिरिजया धृते त्वामगात्। श्रीलक्ष्मी नारायणाभ्यां नमः। सूक्तं रमाङ्कभुवि पङ्कजलोचनं त्वां विप्रे विनिघ्नति पदेन मुदोत्थितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषणमित्यवादीः। श्रीलक्ष्मी नारायणाभ्यां नमः। निश्चित्यते च सुदृढं त्वयि बद्धभावाः सारस्वता मुनिवरादधिरे विमोक्षं त्वामेवमच्युता पुनश्च्युतिदोषहीनं सत्वोच्चयैकतनुमेव वयं भजामः। श्रीलक्ष्मी नारायणाभ्यां नमः। जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिव स्तुतं विष्णो सच्चित्परमरसनिर्द्वैतवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परितापश्रान्त्यै पवनपुरवासिन् परिभजे। श्रीलक्ष्मी नारायणाभ्यां नमः। వృకాసురవధ భృగు పరీక్షణం మను 89వ దశకం సమాప్తం. 90వ దశకం విష్ణు మహత్వం. वृकभृगुमुनिमोहिन्यम्बरीषादिवृत्ते श्वयितव हि महत्वं सर्वसर्वादिजैत्रं स्थितमिह परमात्मन्
निष्कलार्वागभिन्नं किमपि यदवभातं तद्धिरूपं तवैव। श्रीलक्ष्मीनारायणाभ्यां नमः। मूर्तित्रयेश्वर सदाशिवपञ्चकं यत् प्राहुः परात्मवपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे। श्रीलक्ष्मीनारायणाभ्यां नमः। तत्रापि सात्विकतनुं तव विष्णुमाहुः धाता तु सत्त्वविरलो रजसैव पूर्णः सत्त्वोत्कटत्वमपि चास्ति तमो विकार चेष्टादिकं च तव शङ्करनाम्नि मूर्तौ। श्रीलक्ष्मीनारायणाभ्यां नमः। तं च त्रिमूर्त्यतिगतं परपुरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः संसन्त्युपासनविधौ तदपि स्वतस्तु त्वद्रूपमित्यतिदृढं बहुनः प्रमाणम्। श्रीलक्ष्मीनारायणाभ्यां नमः। श्रीशङ्करोऽपि भगवान् सकलेषु तावत् त्वामेव मानयति यो न हि पक्षपाती त्वन्निष्ठमेव स हि नाम सहस्रकादि व्याख्याद्भवत्स्तुतिपरश्च गतिं गतोऽन्ते। श्रीलक्ष्मीनारायणाभ्यां नमः। मूर्तित्रयातिगमुवाच च मन्त्रशास्त्रः आदौ कलाय सुषमं सकलेश्वरं त्वां ध्यानं च निष्कळमसौ प्रणवे खलु त्वामेव तत्र सकलं निजगादनान्यम्। श्रीलक्ष्मीनारायणाभ्यां नमः। समस्तसारे च पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक्सत्यपदत्रिभागतः परं पदं ते कथितं न शूलिनः। श्रीलक्ष्मीनारायणाभ्यां नमः। यद्ब्राह्मकल्प इह भागवत द्वितीया स्कन्धोदितं वपुरनावृतमीशधात्रे तस्यैव नाम हरिसर्वमुखं जगाद श्रीमाधवः शिवपरोऽपि पुराणसारे। श्रीलक्ष्मीनारायणाभ्यां नमः। ये स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या व्यासो हि तेन कृतवानधिकारी हेतोः स्कान्धादिकेषु तव हानिवचोर्धवादैः। श्रीलक्ष्मीनारायणाभ्यां नमः। भूतार्थकीर्तिरनुवादविरुद्धवादौ त्रेधार्धवादगतयः खलु रोचनार्थाः स्कान्दादिकेषु बहवोऽत्र विरुद्धवादाः
त्वत्तामसत्त्वपरिभूत्युपशिक्षणाद्याः श्रीलक्ष्मीनारायणाभ्यां नमः। यत्किञ्चिदप्यविदुषापि विभो मयोक्तम् तन्मन्त्रशास्त्रवचनाद्यभिदृष्टमेव व्यासोक्तिसारमयभागवतोपगीता क्लेशान् विधूय कुरु भक्तिभरं परात्मन्। శ్రీలక్ష్మీ నారాయణాభ్యాం నమః. విష్ణు మహత్వం అను 90వ దశకం సమాప్తం. దశమ స్కంధ పరిచ్ఛేదం సమాప్తం. శ్రీమన్నారాయణీయం సప్తాహ పారాయణ క్రమేణ షష్టమ దివస పారాయణం సంపూర్ణం. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీనారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోపాల శ్రీమన్నారాయణ నారాయణ గోపాల నారాయణ నారాయణ గోపాల లక్ష్మీనారాయణ నారాయణ గోపాల. శుభం భూయాత్.